गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजदेभ्यो नमः। श्रीमते रामानुजाय नमः। ॐ नमो वेङ्कटेशाय। తొంకుంట స్వయంభూ సింహంతో శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేదపఠనంలో భాగంగా ఈరోజు హరి ఓం. వాదశ్చ మే ప్రసవశ్చ మే ప్రేతిశ్చ మే ప్రసిద్ధిశ్చ మే దీతిశ్చ మే क्रतुश्च मे स्वरश्च मे श्लोकश्च मे शपश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आदीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे ज्ञानि च मे स्थीनि च मे परोषि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्तां ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे श्च मे जेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे पश्चिमा च मे ध्राग्रीमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे पशुं च मे महश्च मे क्रीडा च मे मेधा च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्तां ऋतं च मे मृतं च मे यक्षं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे यज्ञेन कल्पन्तां यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविश्च मे ज्ञात्रं च मे सूच्च मे प्रसूच्च मे क्षीरं च मे लयश्च मे यज्ञेन कल्पन्तां शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् उर्क च मे सूनृता च मे वयश्च मे रसश्च मे कृतं च मे मधु च मे सद्धिश्च मे सपीतिश्च मे कृषिश्च मे वृश्चिश्च मे जैत्रं च म औद्भिद्यं च मे यज्ञेन कल्पन्तां रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णातरं च मे कोयवं च मे क्षितं च मे अन्नं च मे क्षच्च मे क्षुच्च मे यज्ञेन कल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपत्यं च म बुद्धिं च म बुद्धिश्च क्लप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्तां व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे निवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् आश्मा च मे मुत्रिका च मे गिरियश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहश्च मे सीसं च मे तपु च मे यज्ञेन कल्पन्ताम् अग्निश्च म अपश्च मे वीरुदश्च म ओषधयश्च मे कृष्णपश्याच्च मे कृष्णपश्यापश्याच्च मे ग्राम्याच्च मे पशवारण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च म हेमश्च म इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा च देवा इन्द्रश्च मे यज्ञेन कल्पन्तां पृथ्वी च म इन्द्रश्च मे अन्तरिक्षम इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् आसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे। अधिपतिश्च म उपासुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणस्य म अश्विनश्च मे पतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे यज्ञेन कल्पन्ताम्। आग्रयणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरस्य म ऐन्द्राग्न्यस्य मे महावैश्वदेवस्य मे मरुत्वतीयास्य मे निष्केवल्यस्य मे सावित्रस्य मे सारस्वतस्य मे पात्नीवतस्य मे हरियोजनस्य मे यज्ञेन कल्पन्तां। स्तुषस्य मे चमसास्य मे वायव्यानि च मे द्रोणकलशस्य मे ग्रावाणस्य मे दिशवने च मे पोतामृत्य म अदवनीयस्य मे वेदिस्य मे बर्हिष्य मे वबृदस्य मे स्वगाकारस्य मे यज्ञेन कल्पन्ताम्। अग्निश्च मे घर्मस्य मे अर्कस्य मे सूर्यस्य मे प्राणस्य मे स्वमेधस्य मे पृथिवी च मे दिदिश्च मे दितिश्च मे ज्योश्च मेऽङ्गलयः शक्परयो दिशस्य मे यज्ञेन कल्पन्ताम्। व्रतं च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रतन्तरे च मे यज्ञेन कल्पन्ताम्। एका च मे तिस्रश्च मे तिस्रश्च मे पञ्चमे पञ्चमे सप्त च मे सुप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च म त्रयोविंशतिश्च मे पञ्चवितश्च म पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे यज्ञेन कल्पन्ताम्। चतस्रश्च मे अष्टौ च मे अष्टौ च मे द्वादश मे द्वादश मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंश्च मे द्वात्रेः षट् मे षट्त्रिश्च मे षट्त्रिश्च मे चत्वारि षट् मे चत्वारि षट् मे चतुश्चत्वारि षट् मे चतुश्चत्वारि षट् मे अष्टा चतुश्चत्वारि षट् मे यज्ञेन कल्पन्ताम्। त्रविश्च मे त्रवी च मे द्वितीयवाच्च मे द्वितीयो हि च मे पञ्चाविश्च मे पञ्चावि च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यो हि च मे यज्ञेन कल्पन्ताम्। षष्ठवाच्च मे षष्ठो हि च मा उक्षा च मे वशा च मा वृषभश्च मे वेहाश्च मे नड्वाश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम्। वाजाय स्वाहा पसवाय स्वाहा विजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पते स्वाहेऽग्ने मुग्धाय स्वाहा मुग्धाय वैनशिनाय स्वाहा विनशिन अन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पते स्वाहाधिपते स्वाहा प्रजापते स्वाहा इयन्ते रान्मित्राय यन्तासि यमन ऊर्जेत्वा सृष्टेत्वा प्रजानां त्वाधिपतये पदित्यायाः आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां सर्वर्यज्ञेन कल्पताम्। उष्टं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां सोमच्च यज्जुश्रुकुच साम च बृहच्च रदन्तरं च स्वर्देवा अगन्मामृता अभूमा प्रजापते प्रजा अभूमा वेट् स्वाहा। वाजस्यनु प्रसवे मातरं महीमदितिं नाम वचसा करामहे। यस्यामिदं विश्वं भुवनमाविवेश तस्यां नो देवा सविता धर्मसा विशत्। विश्वे आज्यमरुतो विश्व ऊती विश्वे भवन्त्वग्नयः समिद्धाः। विश्वे नो देवा अवसागमन्तु विश्वमन्तु द्रविणं वाजो अस्मै वाजो नः सप्तः प्रदिशस्सतस्रो वा परावतः। वाजो नो विश्वैर्देवैर्धनसाताव्यहावतोः। वाजो नो अद्य प्रसूवाति दानं वाजो देवाः ऋतुभिः कल्पयाति। वाजो हिमा सर्ववीरञ्जजान विश्वा आशा वाजपतिर्येयम्। वाजपुरस्ताद्दमज्यतो नो वाजो देवान् हविषा वर्धयाति। वाजो हिमा सर्ववीरं चकार सर्वा आशा वाजपतिर्भवेयं। सं मा सृजामि पयसा पृथिव्या सं मा सृजाम्यद्भिरोषधीः। साहं वाजसनेयमग्ने पयः पृथिव्यां वयः ओषधीषु वयो दिव्यन्तरिक्षे वयोधा पयस्वते प्रदिशः सन्तु मह्यं। देवस्य त्वा सवितुप्रसवेष्णोर्बाहुभ्यां पूष्णो हस्ताभ्यां सरस्वत्यै व्याचो यन्तुर्यन्त्रेणाग्नेः साम्राज्येनाभिषिञ्चामि। ऋताषाढृतनामग्निर्गन्धर्वस्तस्वौषधयो अप्सरसो मुधो नामः। स न इदं ब्रह्मक्षेत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। स हितो विश्वसामा सूर्यो गन्धर्वस्तस्यः मरीचयोऽप्सरस आयुवो नामः। स न इदं ब्रह्मक्षेत्रमातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसोभे कुरुयो नामः। न इदं ब्रह्मक्षेत्रमात्मक्षेत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। इशिरो विश्वभ्यजावातो गन्धर्वस्तस्य आपो अप्सरसः ऊर्जो नामः। स न इदं ब्रह्मक्षेत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। भुज्युः सुपर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तावा नामः। स न इदं ब्रह्मक्षेत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य ऋक्सामान्यप्सरसः एष्ठयो नामः। स न इदं ब्रह्मक्षेत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा। स नो भुवनस्य पते प्रजापते यस्यतः उपरिगृह यस्य वेह अस्मै ब्राह्मणेऽस्मै क्षत्राय महिशर्म यच्च स्वाहा। समुद्रोऽसि नमस्वानार्धदानो शम्भोर्मयो भूरभिमावाहि स्वाहा। मारुतोऽसि मारुतां गणः शम्भोर्मयो भूरसि मावाहि स्वाहा। अवस्यूरसि दुवस्याञ्चमो भूर्मयो भूरभिमावाहि स्वाहा। यास्य अग्ने सूर्ये रुचे दिवमातन्वन्ति रश्मिभिः ताभिर्नो अद्य सर्वाभिरुचे जनाय नस्कृतिः। यावो देवा सूर्ये रुचो गोष्पश्वेषु या रुचः इन्द्राग्निताभिः सर्वाभिरुचं नो धत्त बृहस्पतेः। रुचं नो देहि ब्राह्मणेषु रुचराजसु नस्कृतिः। रुचं विश्वेषु शूद्रेषु मयि देहि रुचारुचं। तत्त्वायामि ब्राह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः। अहेडमानो वरुणेह बोध्युरुषः समाना आयुः प्रवोषि। स्वर्णघर्म स्वाहा स्वर्णार्घ स्वाहा स्वर्णशुक्र स्वाहा स्वर्णज्योति स्वाहा स्वर्णसूर्य स्वाहा। अग्निं युनज्म्यशिवसा घृतेन दिव्या सुपर्णं वयसा बृहन्तं तेन वयं गमेम बुध्रज्ञस्य विष्टवः स्योरुहाना अधीनाकमुत्तमम्। इमौ ते पक्षवजरौ पतत्रिणौ याभ्याः रक्षास्यपहस्यग्नेताभ्यां पतेम सुकृतामुलोकं यत्र हर्षेः जग्मुप्रथमजा पुराणाः। इन्दुर्दक्षस्येन ऋतावा हिरण्यपक्षशक्नो भुरण्योः महान् प्रदस्ते ध्रुवः आनिशत्तो नमस्ते अस्तु मामाहीसीः। दिवो मूर्धासि पृथिव्यानाभिरूर्गपामोषधीना विश्वाशमसप्रदा नमस्पदे। विश्वस्य मूर्धन्नदि तिष्ठसि स्थितः समुद्रे ते उदयमस्म्यायुरपोदित्तो दधिं दिव्यस्पर्जन्यादन्तरिक्षा पृथिव्यास्ततो नो वृष्ट्यावः। इष्टो यज्ञो भृगुभिराशीर्धावसुभिः तस्य न इष्टस्य प्रीतस्य द्रविणेहागमेः। इष्टो अग्निराहुतविवर्तुन इष्टहवेक्स्वगेदं देवेभ्यो नमः। यदा कूतात्समसुस्त्रो धृतो वा मनसो वा संवृतं चक्षुषो वाः तदनुप्रेतसुकृतामुलोकं यत्र ऋषयो जग्मुः प्रथमजा पुराणाः। एतसदस्तपरिते ददामि यमावहच्छेवदं जातवेदाः। अन्वागन्ता यज्ञपतिर्वो अत्रतः स्म जानीत परमे व्योमन्। एतं जानाद परमे व्योमन् देवा सदा स्तवितरूपमस्य। यदागच्छात्पतिभिर्देवया नैरिष्टापूर्ते कृणवातिरस्मैः। उद्बुध्य स्वाग्ने प्रतिजागृहीतमिष्ठापूर्ते स सृजेदामयं च। अस्मिन् तृदस्ते अद्युत्तरस्मिन् विश्वे देवायमानस्य सीदतः। येन वहसि सहसं सहस्रं येना आग्ने सर्ववेदसं तेनेमं यज्ञं नो नयस्वर्देवेषु गन्तरेः। प्रस्तरेण परिधिना सृजा वेद्या च बर्हिषाः रुचेमं यज्ञं यो नयस्वर्देवेषु गन्तरे। यद्दत्तं यत्परादानं यत्पूर्णं याच्च दक्षिणा तदग्निर्वैश्वकर्मणः स्वर्देवेषु नो दद। यत्र धारा अनपेदमज्जोहमदोरुतस्य च या तदग्निर्वैश्वकर्मणः स्वर्देवेषु नो दद। अग्निरस्मि यन्मना जातवेदाकृतं मे चक्षुरमृतम् असन् अर्कस्त्रिधातु रजसो विमान अजस्रोह कर्मोह विर्मसि नामः ऋषो नामास्मि यजोषि नामास्मि सामानि नामासि अग्ने पाञ्चजन्यास्यां पृथिव्यामदे तेषामसि त्वमुत्तमां जीवातवे स्वहा। वार्धहत्याः वार्त्रः हत्याय शुभसे पृतनाशाह्याय इन्द्रत्वा वर्तयामसि सहदासुं पुरोहुतः क्षेन्तमहन्तमित्रं संविनिः गुणार्हम् अभिवृतं वर्धमानं प्रिया रोमपादमिन्द्र रपसा जशन्तः विन इन्द्रमृदो जहि नीचायश्च पृतन्यतः यो अस्मा अभिदासत्यधरं गमयातमः मृगो न भीमकुचरो विश्चावरावतः अगजन्तावरस्याः पविमिन्द्रदिग्मं विशत्रून् दाडिविमृदो नुदस्वः वैश्वानरो न ऊतय अप्रयातु परावतः अग्निर्नः सुष्ठुतिरुपः पृष्ठो पृष्ठो अग्निपृथिव्यां पृष्ठो विश्व ओषधीराभिपेश वैश्वानरः सहसा पृष्ठो अग्निः सनो दिवारिशस्पातु नक्तम् अश्वामतं काममग्ने तवोति अश्वामरैरैव सुवीरम् अश्वामवाचमविवाजयन्तोऽश्यामज्जुम्यमजराजरं तेः वयन्त्ये अय्ये वयन्तेः अद्य ररिमाहि काममुत्तानहस्तानमसोपसद्यः यजिष्ठेन मनसा अयक्षि देवानप्स्रेदता मन्महि विप्रोऽग्नेः दामच्युदग्निरिन्द्रो ब्रह्मदेवो बृहस्पतिः सचेतसो विश्वे देवाः यज्ञं भावन्तु शुभे त्वं यविष्टदाशुसोऽन्रो शृणुधि गिरः रक्षातो ओकमुतत्मनाः। ॐ शान्ति शान्ति शान्तिः।